ॐ सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा। ॐ श्रीकृष्णाय तुभ्यं नमः इति श्रीमद्भागवतमहापुराणं दशमस्कन्धः अथ चतुस्सप्ततितमोऽध्यायः। श्रीशुक उवाच एवं युधिष्ठिरो राजा जरासन्धवधं विभोः कृष्णस्य चानुभावं तं श्रुत्वा प्रीतस्तमब्रवीत्। युधिष्ठिर उवाच येऽस्योस्त्रैलोक्यगुरवः सर्वे लोकमहेश्वराः वहन्ति दुर्लभं लब्ध्वा शिरसैवानुशासनं। स भवानरविन्दाक्षो दीनानां ईशमानिनां दत्तेऽनुशासनं भूमन् तदत्यन्तविडम्बनं न हि एकस्याद्वितीयस्य ब्रह्मणः परमात्मनः कर्मभिर्वर्धते तेजो ह्रसते च यथा रवेः। न वै तेजितभक्तानां ममाहमिति माधव त्वं तवेति च नानाधीः पशूनाम् इव वै कृता। श्रीशुक उवाच इत्युक्त्वा यज्ञिये काले वौरे युक्तान् सरिद्विजः कृष्णानुमोदितः पार्थो ब्राह्मणान् ब्रह्मवादिनः। द्वैपायनो भरद्वाजः सुमन्तुर्गौतमोऽसितः वसिष्ठश्च्यवनः कण्वो मैत्रेयः कवशस्त्रितः विश्वामित्रो वामदेवः सुमतिर्जैमिनीः क्रतुः पैलः पराशरो गर्गो वैशम्पायन एव च अथर्वा कश्यपो दौम्यो रामो भार्गवासुरिः वीतिहोत्रो मधुच्छन्दा वीरसेनो कृतव्रणः उपहूतास्तथा चान्ये द्रोणभीष्मकृपादयः धृतराष्ट्रः सहसुतो विदुरश्च महामतिः ब्राह्मणाः क्षत्रिया वैश्याः शूद्रा यज्ञदिदृक्षवः तत्रेयुः सर्वराजानो राज्ञां प्रकृतयो नृप। ततस्ते देवयजनं ब्राह्मणाः स्वर्णलाङ्गलैः कृष्ट्वा तत्र यतां नायं दीक्षयाञ्चक्रिरे नृपं। हैमाः किलोपकरणा वरुणस्य यथा पुरा इन्द्रादयो लोकपाला विरिञ्च भवसंयुताः सघना सिद्धगन्धर्वा विद्याधरमघोरगाः मुनयो यक्षरक्षांसि गगकिन्नरचारणाः राजानश्च समाहूता राजपत्न्यश्च सर्वशः राजसूयं समीयुस्म राज्ञः पाण्डुसुतस्य वै मेनिरे कृष्णभक्तस्य सोपपन्नमविस्मिताः अयाजयन् महाराजं याजका देववर्चसः राजसूयेन विधिवत् प्राचेतसमिवामराः सौत्येहन्यवनीपालो याजकान् सदसस्पतीन् अपूजयन् महाभागान् यथावत्सु समाहितः सदस्याग्र्यार्हणार्हं वै विमृशन्तः सभासदः नाद्य गच्छन्ननेकान्त्यात् सह देवस्तथा ब्रवीत् अर्हति यच्युतश्रैष्ठ्यं भगवान् सात्वतां पतिः एष वै देवता सर्वा देशकालधनादयः। यदात्मकमिदं विश्वं क्रतवश्च यदात्मकाः अग्निराहुतयो मन्त्राः साङ्ख्यं योगश्च यत्परः एक एवाद्विधीयोऽसौ ऐतदात्म्यम् इदं जगत् आत्मनात्माश्रयः सभ्याः सृजत्यवतिहन्त्यजः विविधानीह कर्माणि
जनयन् यदपेक्षया ईहते यदयं सर्वः श्रेयो धर्मादिलक्षणं तस्मात् कृष्णाय महते दीयतां परमार्हणम् एवं चेत् सर्वभूतानाम् आत्मनश्चार्हणं भवेत् सर्वभूतात्मभूताय कृष्णायानन्यदर्शने देयं शान्ताय पूर्णाय दत्तस्यानन्त्यमिच्छताम् इत्युक्त्वा सः देवोऽभूत् तूष्णीं कृष्णानुभाववित् तच्छ्रुत्वा तुष्टुवुः सर्वे साधु साध्विति सत्तमाः श्रुत्वा द्विजेरितं राजा ज्ञात्वा हार्दं सभासदां समर्हयद्हृषीकेशं प्रीतः प्रणयविह्वलः पादौ अवनिज्यापः शिरसा लोकपावनीः सभार्या सानुजामात्यः सकुटुम्बो वहन्मुधा वासोभिः पीतकौशेयैः पूषणैश्च मगाधनैः अर्हयित्वाश्रुपूर्णाक्षो नाशकत् समवेक्षितुम् इत्थं सभाजितं वीक्ष्य सर्वे प्राञ्जलयो जनाः नमो जयेति नेमुस्तं निपेतुः पुष्पवृष्टयः इत्थं निशम्य दमघोषसुतस्वपीडात् उत्थाय कृष्णगुणवर्णनजातमन्युः उत्क्षिप्य बाहुमिदमाह सदस्यमर्षि संश्रावयन् भगवते परुषाण्यभीतः ईशो दुरत्ययः काल इति सत्यवती श्रुतिः वृद्धानामपि यद्बुद्धिः बालवाक्यैर्विभिद्यते योऽयं पात्रविदां श्रेष्ठा मामन्ध्वं बालभाषितं सदसस्पतयः सर्वे कृष्णो यत्सम्मतोऽर्हणे तपो विद्याव्रतधरान् ज्ञानविध्वस्तकल्मषान् परमर्षिन् ब्रह्मनिष्ठान् लोकपालैश्च पूजितान् सदस्पतीनतिक्रम्य गोपालः कुलपांसनः यथा काकः पुरोढाशं सपर्यां कथमर्हति वर्णाश्रमकुलापेतः सर्वधर्मबहिष्कृतः स्वैरवर्ती गुणैर्हीनः सपर्यां कथमर्हति ययाति नैषां हि कुलं शप्तं सद्भिर्बहिष्कृतं वृतापानरतं शश्वत् सपर्यां कथमर्हति ब्रह्मर्षिसेवितान् देशान् हित्वैते ब्रह्मवर्चसं समुद्रं दुर्गमाश्रित्य बाधन्ते दस्यवः प्रजाः एवमाधीन्य भद्राणि बभाषि नष्टमङ्गलः नोवाच किञ्चित् भगवान् यथा सिंहः शिवारुतं बहवन्निन्दनं श्रुत्वा दुस्सहं तत्सभासदः कर्णौ पिदया निर्जग्मुः शपन्तश्चेदिपमृषा निन्दां भगवतः शृण्वन् तत्परस्य जनस्य वा ततो नापैति यः सोऽपि याद्यधः सुकृताच्युतः ततः पाण्डुसुता क्रुद्धा मत्स्यकैकयसृञ्जयाः उदायुधा समुत्तस्तुः शिशुपालजिगांसवः ततश्चैध्यस्त्वसम्भ्रान्तो जगृहे खड्गचर्मणि भत्सयन् कृष्णपक्षीयान् राज्ञः सदसि भारत तावद्वुत्थाय भगवान् स्वान्निर्वाय स्वयं मृषा शिरः क्षुरान्तचक्रेण जगारापततो नृपोः शब्दः कोलाहलोऽप्यासीत् शिशुपाले हते महान् तस्यानुयायिनो भूपा दुद्रुवोर्जीवितैषिणः चैद्यदेहोत्थितं ज्योतिः
वासुदेवं वुपाविशत् पश्यतां सर्वभूतानाम् उल्केव भुवि काच्युता जन्मत्रयानुगुणित वैरसमृद्धया धिया ध्यायन्स्तन्मयतां यातो भावो हि भवकारणं ऋत्विग्भ्यः ससदस्येभ्यो दक्षिणां विपुलामधात् सर्वान् सम्पूज्य विधिवत् चक्रे वभृतमेकराट् साधयित्वा क्रतुं राज्ञः कृष्णो योगेश्वरेश्वरः उवास कतिचिन्मासान् सुहृद्भिरभियाचितः ततोऽनुज्ञाप्य राजानम् अनिचन्तम् अपीश्वरः ययौ स भार्यः सामात्यः स्वपुरं देवकीसुतः वर्णितं तदुपाख्यानं मया ते बहुविस्तरं वैकुण्ठवासिनोर्जन्म विप्रशापात् पुनः पुनः राजसूयावभृत्येन स्नातो राजा युधिष्ठिरः ब्रह्मक्षत्रसभामध्ये शुशुभे सुरराडिव राज्ञा सभाजिता सर्वे सुरमानवकेचराः कृष्णं क्रतुं च शंसन्तः स्वदामानिययुर्मुधा दुर्योधनमृते पापं कलिं कुरुकुलामयं यो न सेहे श्रियं स्पीतां दृष्ट्वा पाण्डुसुतस्य तां य इदं कीर्तयेद्विष्णोः कर्म चैद्यवधादिकं राजमोक्षं विधानं च सर्वपापैः प्रमुच्यते। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे शिशुपालवधो नाम चतुस्सप्ततितमोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीकृष्णाय तुभ्यं नमः। इति श्रीमद्भागवतमहापुराणं दशमस्कन्धः अथ पञ्चसप्ततितमोऽध्यायः। राजोवाच अजातशत्रोस्तं दृष्ट्वा राजसूयमहोदयं सर्वे मुमुदिरे ब्रह्मन् नृदेवाये समागताः दुर्योधनं वर्जयित्वा राजानः सर्षय सुराः इति श्रुतं नो बहवन् तत्र कारणमुच्यताम्। ऋषिरुवाच पितामहस्य ते यज्ञे राजसूये महात्मनः बान्धवाः परिचर्यायां तस्यासन् प्रेमबन्धनाः भीमो महानसाध्यक्षो धनाध्यक्षः सुयोधनः सहदेवस्तु पूजायां नकुलो द्रव्यसाधने गुरुशुश्रूषणे जिष्णुः कृष्णः पादावने जने परिवेशेन द्रुपदजा कर्णोदाने महामनाः युयुधानो विकर्णश्च हार्दिक्यो विदुरादयः बाह्लीकपुत्रा भूर्याध्या ये च सन्तर्दनादयः निरूपिता महायज्ञे नानाकर्मसु ते तदा प्रवर्तन्ते स्म राजेन्द्र राज्ञः प्रियचिकीर्षवः ऋत्विक्सदस्य बहुवित्सु सुहृत्तमेषु स्विष्टेषु सोनृतसमर्हणदक्षिणाभिः चैद्ये च सात्वतपतेश्चरणं प्रविष्टे चक्रुस्ततस्त्ववभृतस्नपनं द्युनद्याम् मृदङ्गशङ्कपणवदुन्दोर्यानकगोमुखाः वादित्राणि विचित्राणि नेदुरावभृतोत्सवे नर्तक्यो न नृतुर्हृष्टा गायकायूतशो जगुः वीणा वेणुतलोन्नादः
तेषां सद्दिवमस्पृशत् चित्रध्वजपताकाग्रैः इबेन्द्रस्यन्धनार्वभिः स्वलङ्कृतैर्भटैर्भूपा निर्ययुरुक्ममालिनः यदुसृज्य काम्बोज कुरुकेकयकोसलाः कम्पयन्तो भुवं सैन्यैः यजमानपुरःसराः सद्यस्यद्विग्द्विजश्रेष्ठा ब्रह्मघोषेण भूयसा देवर्षिपितृगन्धर्वाः तुष्टुवुः पुष्पवर्षिणः स्वलङ्कृता नरा नार्यो गन्धस्रग्भूषणाम्बरैः विलिम्पन्त्योऽभिषिञ्चन्त्यो विजह्रुर्विविधैरसैः तैलगोरसगन्धोद हरिद्रासान्द्रकुङ्कुमैः पुंभिर्लिप्ताः प्रलिम्पन्त्यो विजह्रुर्वारयोषितः गुप्तानृभिर्निरगमन्मुपलब्धुमेतद् देव्यो यथा दिवि विमानवरैर्नृदेव्यः तामातुलेयसखिभिः परिषिच्यमानाः सौरीडहासविकसद्वदना विरेजुः तादेवरानुतसखिंसिशिचोर्धृतिभिः क्लिन्नाम्बरा विवृतकातरकुचोर्मध्याः औत्सुक्यमुक्तकभराच्यवमानमाल्याः क्षोभं तदुर्मलधियां रुचिरैर्विहारैः ससम्राड्रतमारूढः सदश्वं रुक्ममालिनं व्यरोचत स्वपत्नीभिः क्रियाभिः क्रतुराडिव पत्नी संयाजावभृत्यैः चरित्वा ते तं ऋत्विजः आच्छान्तं स्नापयाञ्चक्रुः गङ्गायां सह कृष्णया देवदुन्दुभयो नेदुः नरदुन्दुभिः समं मुमुचुः पुष्पवर्षाणि देवर्षि पितृमानवाः सस्नुस्तत्र ततः सर्वे वर्णाश्रमयुता नराः महापातक्यपि यतः सद्यो मुच्येत किल्बिषात् अथ राजा हते क्षौमे परिदाय स्वलङ्कृतः ऋत्विक्सदस्य विप्राधीन् आनर्चाभरणाम्बरैः बन्धुज्ञातिनृपान्मित्र सुहृदोऽन्यांश्च सर्वशः अभीक्ष्णं पूजयामास नारायणपरो नृपः सर्वे जनासुररुचो मणिकुण्डलस्रग् उष्णीषकञ्चुकदुकूलमहार्घ्यहाराः नार्यश्च कुण्डलयुगालकवृन्दजुष्ट वक्त्रश्रियः कनकमेकलया विरेजुः अतर्द्विजो महाशीलाः सदस्या ब्रह्मवादिनः ब्रह्मक्षत्रियविक्षुद्रा राजानो ये समागताः देवर्षि पितृभूतानि लोकपाला सहानुगाः पूजितास्तमनुज्ञाप्य स्वधामानि ययुर्नृप हरिदासस्य राजर्षेः राजसूयमहोदयं नैवातृप्यन् प्रशंसन्तः पिबन्मर्त्योऽमृतं यथा ततो युधिष्ठिरो राजा सुहृत्सम्बन्धि बान्धवान् प्रेम्णा निवासयामास कृष्णं च त्यागकातरः भगवानपि तत्राङ्ग न्यवात्सीत् तत्प्रियङ्करः प्रस्थाप्य यदुवीरांश्च साम्बादींश्च कुशस्थलीं इत्थं राजा धर्मसुतो मनोरथमहार्णवं सुदुस्तरं समुत्तीर्य कृष्णेनासीत् गतज्वरः एकदान्तः पुरे तस्य वीक्ष्य दुर्योधनश्रियम् अतप्यद्राजसूयस्य महीत्वं चाच्युतात्मनः
यस्मिन् नरेन्द्रदितिजेन्द्रसुरेन्द्रलक्ष्मीः नानाविभान्ति किल विश्वसृजोपक्लृप्ताः ताभिः पतीन्द्रुपतराजसुतोपतस्ते यस्यां विषक्तहृदयः कुरुराडतप्यते यस्मिंस्तदा मधुपतेर्महिषी सहस्रं श्रोणीभरेण शनकैः क्वणदाङ्घ्रिशोभं मध्ये सुचारुकुचकुङ्कुमशोणहारं श्रीमन्मुखं प्रचलकुण्डलकुन्तलाढ्यं सभायामयक्लृप्तायां क्वापि धर्मसुतोऽधिराटे वृतोऽनुजैर्बन्धुभिश्च कृष्णेनापि स्वचक्षुषा आसीनः काञ्चने साक्षाद् आसने मघवान् इव पारमेष्ट्यश्रियाजुष्टः स्तूयमानश्च वन्दिभिः तत्र दुर्योधनो मानी परीतो भ्रातृभिर्नृप किरीटमालिन्यविशद् असिहस्तः क्षिपन् रुषा स्थलेभ्यः गृह्णाद्वस्त्रान्तं जलमत्वा स्थले पतते जले च स्थलवद्भ्रान्त्या मयमाया विमोहितः जगास भीमस्तं दृष्ट्वा स्त्रियो नृपतयो परे निवार्यमानाप्यङ्ग राज्ञा कृष्णानुमोदिताः सव्रीडितो वाग्वदनो रुषा ज्वलन् निष्क्रम्य तूष्णीं प्रययौ गजाह्वयं हा हेति शब्दः सुमहानभूत्सताम् अजातशत्रुर्विमनायिवाभवत् बभूव तूष्णीं भगवान् भुवो भरं समुज्जिहीर्षूर्भ्रमति स्म यदृशा एतत्ते विहितं राजन् यत्पृष्टोऽहम् इह त्वया सूयोदनस्य दौरात्म्यं राजसूये महाक्रतौ। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे दुर्योधनमानभङ्गो नाम पञ्चसप्ततितमोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीकृष्णाय तुभ्यं नमः। इति श्रीमद्भागवत महापुराणं दशमस्कन्धः अथ षट्सप्तितमः अध्यायः। श्रीशुक उवाच अतान्यदपि कृष्णस्य शृणु कर्माद्भुतं नृप क्रीडा नरशरीरस्य यथासौ बपतिर्हतः शिशुपालसकशाल्वो रुक्मिण्युद्वागागतः यदुभिर्निर्जितः सङ्ख्ये जरासन्धादयस्तताम् शाल्वः प्रतिज्ञामकरोत् शृण्वतां सर्वभूभुजाम् अयादवीं क्ष्मां करिष्ये पौरुषं मम पश्यत इति मूढः प्रतिज्ञाय देवं पशुपतिं प्रभुम् आराधयामास नृप पांसुमुष्टिं सकृद्ग्रसन् संवत्सरान्ते भगवान् आशुतोष उमापतिः वरेण चन्दयामास शाल्वं शरणमागतं देवासुरमनुष्याणां गन्धर्वोरगरक्षसाम् अभेद्यं कामगं वौरे सयानं वृष्णिभीषणं ततेति गिरिशादिष्टो मयः परपुरञ्जयः पुरं निर्माय शाल्वाय प्राधात् सौभमयस्मयं स लब्ध्वा कामगम्यानं तमोदामधुरासदं ययोद्वारवतीं शाल्वो वैरं वृष्णिकृतं स्मरन् निरुध्य सेनया शाल्वो महत्या भरतर्षभ पुरीं बभञ्जोपवनानि उद्यानानि च सर्वशः सगोपुराणि द्वाराणि
प्रासादाटालतोळिकाः विहारान् स विमानाग्र्यात् निपेतु शस्त्रवृष्टयः शिलाद्रुमाश्चाशनयः सर्पासारशर्कराः प्रचण्डश्चक्रवातोऽभूत् रजसाच्छादिता दिशः इत्यर्ध्यमाना सौभेन कृष्णस्य नगरी वृषं नाभ्यपद्यत शं राजन् त्रिपुरेण यतामहि प्रद्युम्नो भगवान् वीक्ष्य बाध्यमानानि जाः प्रजाः मा बैष्टेत्यभ्यधाद् वीरो रथारूढो महायशाः सात्यकिश्चारुदेष्णश्च साम्बो क्रूरः सहानुजः हार्दिक्यो भानुविन्दश्च गदश्च शुकसारणौ अपरे च महेश्वासा रथयूतपयूतपाः निर्ययोर्दंशिता गुप्ता रते बाष्वपदातिभिः ततः प्रववृते युद्धं शाल्वानां यदुभिः सह यतासुराणां विबुधैः तुमुलं लोमहर्षणं ताश्च सौभपतेर्माया दिव्यास्त्रैरुक्मिणी सुतः क्षणेन नाशयामास नैषं तमयिवोष्णगुः विव्याद पञ्चविंशत्या स्वर्णपुङ्कैरयोमुखैः शाल्वस्य ध्वजिनीपालं शरैर्सन्नतपर्वभिः शतेनाताडयच्चाल्वं एकैकेनास्य सैनिकान् दशभिर्दशभिर्नेतॄन् वाहनानि त्रिभिस्त्रिभिः तदद्भुतं महत्कर्म प्रद्युम्नस्य महात्मनः दृष्ट्वा तं पूजयामासुः सर्वे स्वपरसैनिकाः बहुरूपैकरूपं तद् दृश्यते न च दृश्यते मायामयं मयकृतं दुर्विभाव्यं परैरभूत् क्वचिद् भूमौ क्वचिद् व्योम्नि गिरिमूर्ध्नि जले क्वचित् अलातचक्रवद् भ्राम्यते सौभं तद्दुरवस्थितं यत्र यत्रोपलक्ष्येत स सौभः सह सैनिकः शाल्वस्ततस्ततो मुञ्चन् शरान् सात्वतयूतपाः शरैरग्न्यर्कसंस्पर्शैः आशीर्दिशदुरासदैः पीड्यमानपुराणीकः शाल्वो मुह्यत्परेरितैः शाल्वानीकपशस्त्रौघैः वृष्णिवीराभृशार्दिताः न तत्यजूरणं स्वं स्वं लोकद्वयजिगीषवः शाल्वामात्योद्युमान्नाम प्रद्युम्नं प्राक् प्रपीडितः आसाद्य गदया मौर्व्या व्याहत्य व्यनदद्बलि प्रद्युम्नं गदया शीर्ण वक्षस्थलमरिन्दमम् अपोवाहरणात् सूतो धर्मविद्दारुकात्मजः लब्धसंयो मुहूर्तेन कार्ष्णीसारथिमब्रवीत् अहो असाद्विदं सूत यद्रणान्मे स्पसर्पणं न यधूनां कुले जातः श्रूयते रणविच्युतः विना मत्क्लेबचित्तेन सूतेन प्राप्तकिल्बिषात् किं नु वक्ष्येऽभि संगम्य पितरौ रामकेशवौ युद्धात् सम्यगपक्रान्तः पृष्टस्तत्रात्मनः क्षमं व्यक्तं मे कथयिष्यन्ति असन्त्यो भ्रातृजामयः क्लैभ्यं कथं वीर तवान्यैः कथ्यतां मृधे सारथिरुवाच धर्मं विजानतायुष्मन् कृतमेतन्मया विभो सूतः कृच्छ्रगतं रक्षेद् रतिनं सारथिं रति एतद्विदित्वा तु भवान् मया पोवाहितोरणात् उपसृष्टः परेणेति मूर्छितो गदया हतः। ॐ इति श्रीमद्भागवते महापुराणे
पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे शाल्वयुद्धे षट्सप्ततितमोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।